నెల్లూరు రంగనాయలపేటలో వేంచేసి ఉన్న శ్రీ తల్పగిరి రంగనాథ స్వామివారి దేవస్థానంలో శ్రావణ శుక్రవారం సందర్భంగా ఘనంగా సామూహిక వరలక్ష్మి వ్రతాలు నిర్వహించారు. प्राप्यपूर्ण्ये नमः आनन्दरूपाय नमः सर्वाप्तिशालिन्ये नमः शक्तिनायिकाय नमः हिरण्यवर्णाय नमः हिरण्यप्राकाराय नमः योगक्षेमभाय नमः सर्वसुलभाय नमः इच्छाक्रियात्मकाय नमः कर्माग्राणमुख्ये नमः फलाख्ये नमः जयप्रभाय रूपाय नमः सत्योभयात्मकाय नमः मनोज्ञेयाय नमः ज्ञानगम्याय भगव्याय नमः जगद्गदाय नमः प्रमेयाय नमः अग्र्याय नमः सूक्ष्माय नमः फलनिर्वाणदायिने नमः गीताय नमः तत्त्वसिद्धाय नमः योगसिद्धाय नमः महेश्वर्ये नमः विष्णुरूपे नमः भाविकाय नमः सत्यकथाय नमः सर्वपालिके नमः लक्ष्यमाणाय नमः लक्ष्ययुक्ते नमः सुभावाय नमः वेष्टरश्रुते नमः स्मितामनाय नमः चारुदत्ते नमः निर्मलाभ्ये नमः महास्तन्ये नमः सिद्धवेत्ये नमः भगवत्ये नमः सुपान्ताय नमः भारतवाण्ये नमः मनोरमाय नमः पद्मिन्ये नमः मंदगमनाय नमः चतुर्दंत्राय नमः चतुर्भुजाय नमः शुभलेखाय नमः विलासभ्रुवे नमः शुभवाण्ये नमः कलावत्ये नमः रुजुनासाय नमः कवरवा नेत्रे पूजयामि रत्नौ पूजयामि शिर पूजयामि सर्वाण्येन्द्राणि पूजयामि स्तनौ पूजयामि भुजद्वयं पूजयामि कंठं पूजयामि मुखं पूजयामि श्री भगवदाज्ञा भगवत् कैंकर्यरूपं वर्षे वर्षे प्रयुक्त वरलक्ष्मी देवता उद्देश्य ఈ పోస్ట్ నచ్చితే లైక్ కొట్టండి లేదంటే కామెంట్ చేయండి బట్ సబ్స్క్రైబ్ చేయడం మర్చిపోకండి.